एकत्रिंशत् सर्गः श्रीरामकथाकथनम्। एवं बहुविधां चिन्तां चिन्तयित्वा महाकपिः संश्रवे मधुरं वाक्यं वैदेह्या व्याजहारः। राजा दशरथो नाम गतकुञ्जरवाजिमान् पुण्यशीलो महाकीर्तिर्ऋजुरासीन् महायशाः। राजर्षीणां गुणश्रेष्ठस्तपसाचर्षिभिः समः। चक्रवर्तिकुले जातः पुरन्दरसमो बले अहिंसारतिरक्षुद्रो घृणी सत्यपराक्रमः। मुख्यश्चेक्ष्वाकुवंशस्य लक्ष्मीवान् लक्ष्मीवर्धनः। पातिव्यञ्जनैर्युक्तः पृथुश्रीपातिवर्षभः। पृथिव्यां चतुरन्तायां विश्रुतसुखदः सुखी। तस्य पुत्रप्रियो ज्येष्ठस्ताराधिपनिभाननः। रामो नाम विशेषज्ञ श्रेष्ठ सर्वधनुष्मताम्। रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता जीवलोकस्य धर्मस्य च परन्तपः। तस्य सत्याभिसन्धस्य वृद्धस्य वचनात् पितुः सभार्यः सह च भ्रात्रा वीरः प्रव्राजितो वनम्। तेन तत्र महारण्ये मृगयां परिधावता राक्षसा निहता शूरा बहवः कामरूपिणः। जनस्थानवदं श्रुत्वा हतौ च खरदूषणौ। ततस्त्वमशापः कृता जानकी रावणेन तु वञ्चयित्वा वने रामं मृगरूपेण मायया। समागमानस्तां देवीं रामसीतामनिन्दिताम् आससादवने मित्रं सुग्रीवं नाम वानरं। ततः स वालिनं हत्वा रामः परपुरञ्जयः प्रायच्छत्कपिराज्यं तत् सुग्रीवाय महाबलः। सुग्रीवेणापि सन्दिष्टा हरयः कामरूपिणः दिक्षु सर्वासु तां देवीं विचिन्वन्ति सहस्रशः। अहं सम्पाति वचनात् शतयोजनमायतम् तस्या हेतुर्विशालाक्ष्या सागरं वेगवान् प्लुतः। यथा रूपां यथा वर्णां यथा लक्ष्मीं विनिश्चिताम् अस्रौषं राघवस्याहं चेयमासादिता मया। वीररामैव मुक्त्वासौ वाचं वानरपुङ्गवः। जानकी चापि तच्छ्रुत्वा विस्मयं परमं गता। ततः सा वक्रकेशां ता सुकेशीकेशसंवृतम् उन्नम्य वदनं भीरुः शिंशपावृक्षमैक्षत। निशम्य सीता वचनं कपेश्च दिशश्च सर्वाः प्रदिशश्च वीक्ष्य स्वयं प्रहर्षं परमं जगाम। सर्वात्मना राममनुस्मरन्ती सा तिर्यगूर्ध्वं च तथाप्यधस्तान् निरीक्षमाणा तमचिन्त्य बुद्धिं। ददर्श पिङ्गाधिपतेरमात्यं वातात्मजं सूर्यमिवोदयस्थम्। इति श्रीमद् रामायणे सुन्दरकाण्डे 31 सर्गः। 32 सर्गः सीता हनुमद्दर्शनम्। ततः शाकान्तरे लीनं दृष्ट्वा चलितमानसा वेष्टितार्जुनवस्त्रं तं विद्युत्सङ्घातपिङ्गलं। सा ददर्श कपिं तत्र प्रश्रितं प्रियवादिनं फुल्लाशोकोत्कराभासं तप्तचामीकरेक्षणं। मैथिली चिन्तयामास विस्मयं परमं गता। अहो भीममिदं रूपं वानरस्य दुरासदम् दुर्निरीक्ष्यमिति ज्ञात्वा पुनरेव मुमोहसा विललापभृशं सीता करुणं भयमोहिता। राम रामेति दुःखाता लक्ष्मणेति च भामिनी रुरोध बहुधा सीता मन्दं मन्दस्वरा सती। सा तं दृष्ट्वा हरिश्रेष्ठं विनीतवदुपस्थितं मैथिली चिन्तयामास स्वप्नोऽयमिति भामिनी। सा वीक्षमाणा पृथुभुग्नवक्त्रं शाकामृगेन्द्रस्य यथोक्तकारं। ददर्श पिङ्गाधिपतेरमात्यं वातात्मजं बुद्धिमतां वरिष्ठम्। सा तं समीक्ष्यैव भृशं विसंज्ञा गतासु कल्पेव बभूव सीता। चिरेण संज्ञां प्रतिलभ्य भूयो विचिन्तयामास विशालनेत्रा। स्वप्ने मयायं विकृतोऽध्यदृष्टं शाखामृगशास्त्रगणैर्निषिद्धाः। स्वस्त्यस्तु रामाय स लक्ष्मणाय तथा पितुर्मे जनकस्य राज्ञः। स्वप्नोऽपि नायं न हि मेऽस्ति निद्रा
शोकेन दुःखेन च पीडितायाः सुखं हि मे नास्ति यतो विहीना तेनेन्दुपूर्णप्रतिमाननेन रामेति रामेति सदैव बुद्ध्या विचिन्त्य वाचा ब्रुवती तमेव तस्यानुरूपां च कथां तमर्थमेवं प्रपश्यामि तथा शृणोमि अहं हि तस्याद्य मनोभावेन सम्पीडिता तद्गता सर्वभावा विचिन्तयन्ती सततं तमेव तथैव पश्यामि यथा शृणोमि मनोरथस्यादिति चिन्तयामि तथापि बुद्ध्या च वितर्कयामि किं कारणं तस्य हि नास्ति रूपं सुव्यक्तरूपश्च वदत्ययं मां नमोऽस्तु वाचस्पतये सवज्रिने स्वयंभुवे चैव हुताशनाय च अनेन चोक्तं यदिदं ममाग्रतो वनौकसा तच्च यथा तथास्तु नान्यथा इति श्रीमद् रामायणे सुन्दरकाण्डे 32 सर्गः।